हरे हरे राम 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 हरे हरे। हरे कृष्ण। हरे कृष्ण। बालकः अद्य पठति, बालकः श्वः पठिष्यति। बालकः अद्य खादति, बालकः श्वः खादिष्यति। बालकः अद्य क्रीडति, बालकः श्वः क्रीडिष्यति। पठति, पठिष्यति। वदति, वदति, वदिष्यति। सम्यक्। लिखति, लिखति, लेखिष्यति। पाठयति, पाठयति पाठिष्यति पाठयिष्यति। सम्यक्। पाठयिष्यति आगच्छति, आगच्छति आगमिष्यति। आगमिष्यति नमति। नमिष्यति शिरस्त्रति करोमि। सम्यक्। वदति, वदिष्यति। पठति, पठिष्यति। लिखति, लेखिष्यति। सम्यक्। पाठयति, पाठयति पाठयिष्यति। आगच्छति, आगच्छति गमिष्यति। आगच्छति, आगमिष्यति। नमति, नमति नमस्यति नमति, नम्स्यति। नमस्यति। मिलति, मिलिष्यति मिलिष्यति। पृच्छति, पृच्छयति कथयति, कथयति कथयिष्यति पिबति, पिबति पास्यति खादति, खादति गच्छति, गच्छति गमिष्यति गमिष्यति। क्रीडति, क्रीडति क्रीडिष्यति क्रीडति, धावति, धावति धावयिष्यति चलति, चलयति चालयति, चालयति उत्पतति, उत्पतति उत्पतयिष्यति पतति, पतति पतिष्यति नयति, नयति नयिष्यति नेष्यति। आनयति, आनयति, आनेष्यति। नृत्यति, नृत्यति नर्तिष्यति। पश्यति, पश्यति दृश्यति पश्यति, द्रक्ष्यति। द्रक्ष्यति गायति, गास्यति। ध्यायति, गायस्यति। ध्यास्यति, अनुभवति, अनुभविष्यति अवगच्छति, अवगच्छति अवगमिष्यति। भवति, भविष्यति अस्ति, अस्ति भविष्यति वसति, वसति वत्स्यति, उत्तिष्ठति, उत्तिष्ठति उत्थास्यति, उत्थास्यति, उपविशति, उपवेक्ष्यति, आह्वयति, आह्वयति आह्वास्यति,
आहवास्यति आहवास्यति उद्घाटयति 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 उद्घाटयिष्यति कर्तयति कर्तयति कर्तयिष्यति पचति पचति पश्यति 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 पक्ष्यति सम्यक् परिवेशयति परिवेशयति प्रक्षालयति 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 प्रक्षालयिष्यति सम्यक् पूरयति पूरयति पूरयिष्यति पूरयिष्यति इच्छति एष्यति एषिष्यति सूचयति सूचयिष्यति स्मारयति स्मारयिष्यति स्मरति स्मरयिष्यति चिन्तयति चिन्तयिष्यति स्थापयति स्थापयिष्यति धारयति धारयिष्यति प्रेषयति प्रेषयिष्यति हसति हसति हसयति प्रीणयति प्रीणयिष्यति रचयति रचयिष्यति रचयिष्यति द्वेषयति द्वेषयिष्यति निन्दति निन्दति निन्दयिष्यति निन्दिष्यति निन्दिष्यति ताडयति ताडयति तर्जयति तर्जयति सम्यक् दूषयति दूषयिष्यति त्यजति त्यजति अटति अटष्यति करोति करिष्यति शृणोति शृणोष्यति श्रोष्यति ददाति दास्यति जानाति ज्ञास्यति शक्नोति शक्ष्यति स्वीकरोति स्वीकरिष्यति गृह्णाति ग्रहीष्यति क्रीणाति क्रेष्यति रोदिति रोदिष्यति बालकः पठति बालकः पठिष्यति बालकः अद्य पठति बालकः श्वः पठिष्यति बालकः लिखति बालकः लेखिष्यति क्रियापदकोष्टकमस्ति वा शेर् स्क्रीन् आवश्यकं वा वाक्यं वदामः बालकः छात्रः जनकः किमपि बालकः वदति बालकः वदिष्यति बालकः पठति बालकः पठिष्यति वदन्तु बालकः लिखति बालकः लिखिष्यति लेखिष्यति बालकः पाठयति बालकः पाठयिष्यति बालकः गच्छति बालकः आगच्छति बालकः आगमिष्यति बालकः नमति बालकः सर्वे वदन्तु सर्वे अभ्यासं कुर्मः बालकः नमति बालकः नमति बालकः नमस्यति बालकः मिलति बालकः मेलिष्यति बालकः पृच्छति बालकः प्रक्ष्यति
सम्यक् जयकुमार महोदय कथयति। बालक कथयति, बालकाः कथयिष्यति। बालकः कथयति, बालकः बालकः कथयिष्यति। एकः कथयति। बालकः एव, बालकाः न। बालकः बालकः कथयति, बालकः कथयति, बालकः कथयति, बालक कथयिष्यति। हम्म, बालक पिबति, बालक पास्यति। हम्म, बालक खादति, बालक खादिष्यति। बाल सम्यक्। दानिका भगिनी। बालकः गच्छति, बालकः गमिष्यति, बालकः क्रीडति, बालकः क्रीडिष्यति, बालकः तरति, बालकः तरिष्यति। सम्यक्। पूनम भगिनी। बालकः धावति, बालकः धाविष्यति, बालकः चलति, बालकः चलिष्यति, बालकः चालयति, बालकः चालिष्यति, चालयिष्यति। सम्यक्। चालयिष्यति। मुरारी गोपाल दास महोदय। बालकः पीबति, बालकः पश्यति, बालकः पतति, बालकः पतिष्यति। बालकः खादति, बालकः खादिष्यति, खादिष्यति। बालकः पीबति, बालकः पश्यति, बालकः गच्छति, बालकः गमिष्यति। उत्तमं। सम्यक्। मौलिका वदतु। बालकः आगच्छति, बालकः बालकः आगच्छति, बालकः आगमिष्यति। आगमिष्यति, बालकः गच्छति, बालकः गमिष्यति। उत्तमं। बालकः पठति, बालकः पठति, बालकः पठिष्यति। उत्तमं। सम्यक्। बालकः पठिष्यति, बालकाः पठिष्यन्ति। बालकः खादिष्यति, बालकाः खादिष्यन्ति। बालकः लेखिष्यति, बालकाः लेखिष्यन्ति। पठिष्यति, पठिष्यन्ति। लेखिष्यति, लेखिष्यन्ति। वदिष्यति, वदिष्यति। वदिष्यन्ति। पठिष्यति, पठिष्यति, पठिष्यन्ति, लेखिष्यति, लेखिष्यति, लेखिष्यन्ति। पाठयिष्यति, पाठयिष्यति, आगमिष्यति, आगमिष्यन्ति, नम्स्यति, मेलिष्यति, मेलिष्यन्ति, प्रक्ष्यति, प्रक्ष्यन्ति, कथयिष्यति, पास्यति, खादिष्यति, गमिष्यति। सम्यक्। वाक्यं वदामः। बालकः गमिष्यति, बालकाः गमिष्यन्ति। क्रीडिष्यति, बालकः क्रीडिष्यति, तरिष्यति, धाविष्यति, बालकाः धाविष्यन्ति, चलिष्यति, बालकः चलिष्यति, बालकाः चलिष्यन्ति, चालिष्यन्ति, चालयिष्यति, बालकः चालयिष्यति, बालकाः चालयिष्यन्ति। उत्तमम्। बालकः पठिष्यति, अहं पठिष्यामि। बालकः लेखिष्यति, अहं लेखिष्यामि। वदिष्यति, वदिष्यामि।
वदिष्यति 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 वदिष्यामि वदिष्यामि पठिष्यति पठिष्यति पठति पठिष्यामि पठिष्यामि लिखिष्यति लेखिष्यति लिखति लेखिष्यामि लिखिष्यामि पठयिष्यति पाठयति पाठयिष्यति पाठयिष्यामि पाठयिष्यामि आगमिष्यति आगमिष्यति आगमिष्यामि आगमिष्यामि नमति नमस्ति नमामि नमिष्यामि मेलिष्यति मेलिष्यति मेलिष्यामि पृच्छति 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 पृच्छामि पृच्छामि कथयिष्यति खादयिष्यामि कथयिष्यति कथयिष्यामि कथयिष्यामि अहं कथयिष्यामि वयं कथयिष्यामः अहं पठिष्यामि वयं पठिष्यामः वदिष्यामि वदिष्यामः पठिष्यामि पठिष्यामः पठिष्यामः लेखिष्यामि लेखिष्यामि लेखिष्यामः पाठयिष्यामि पाठयिष्यामि पाठयिष्यामः आगमिष्यामि आगमिष्यामि आगमिष्यामः नम्स्यामि नमस्यामि नमः मेलिष्यामि मेलिष्यामि मेलिष्यामः प्रक्ष्यामि प्रक्ष्यामि प्रक्ष्यामः उत्तमं सम्यक् वदिष्यति वदिष्यन्ति वदिष्यामि वदिष्यामः पठिष्यति पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः लेखिष्यति लेखिष्यति लेखिष्यामि लेखिष्यामि लेखिष्यति लेखिष्यन्ति लेखिष्यामि लेखिष्यामः पाठयिष्यति श्रीरञ्जनी पाठयिष्यति पाठयिष्यन्ति पाठयिष्यामि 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 पाठयिष्यामः आगमिष्यति आगमिष्यति आगमिष्यामति आगमिष्यति पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः चिन्ता नास्ति वदतु आगमिष्यति आगमिष्यति आगमिष्यन्ति आगमिष्यामि आगमिष्यामः उत्तमं नम्स्यति नम्स्यति नमिष्यन्ति नमिष्यामि नमिष्यामः नम्स्यामि नमिष्यामि नम्स्यामि सम्यक् अनन्तमहोदय मेलिष्यति मेलिष्यति मेलिष्यन्ति अहं मेलिष्यामि वयं मेलिष्यामः प्रक्ष्यति प्रक्ष्यति प्रक्ष्यन्ति प्रक्ष्यन्ति प्रक्ष्यामि प्रक्ष्यामः प्रक्ष्यामः कथयिष्यति कथयिष्यति कथयिष्यन्ति कथयिष्यामि कथयिष्यामः सम्यक् मौलिक पास्यति पास्यति मौलिक वदतु पास्यति पास्यति पिबति न पास्यति पास्यन्ति पास्यन्ति पिबति पास्यामि पीतावन् पीतवती एवं नास्ति पीतवा पातुम् एवं नास्ति अन्य कः वदति अरविन्द महोदय पास्यति पास्यति पास्यन्ति पास्यामि पास्यामः अग्रे खादिष्यति खादिष्यन्ति खादिष्यामि खादिष्यामः गमिष्यति गमिष्यन्ति गमिष्यामि गमिष्यामः क्रीडिष्यति क्रीडिष्यन्ति क्रीडिष्यामि
क्रीडिष्यामः हम्म, करिष्यति करिष्यन्ति करिष्यामि करिष्यामः दाविष्यति दाविष्यन्ति दाविष्यामि दाविष्यामः सम्यक्। अग्रे कः वदति मौलिक महोदय? चलशयति आ चलशयन्ति चलशयामि चलशयामः हम्म, चलयष्यति चलिष्यामि अत्र भिन्नमस्ति। चलिष्यति चलिष्यामि चलिष्यन्ति चलिष्यामि चलिष्यामः। चलिष्यन् चालयिष्यति चालयिष्यति चालयिष्यन्ति चालयिष्यामि चालयिष्यामः उत्पत्तिष्ठति उत्पत्तिष्ठति उत्पतिष्यति उत्पत्तिष्ठति उत्पत्तिष्ठयामि उत्पत्तिष्ठयामि उत्पत्तिष्ठयामः प्रतिष्ठयति प्रतिष्ठयामि प्रतिष्ठयामि प्रतिष्ठयामः पतिष्यति पतिष्यन्ति पतिष्यामि पतिष्यामः। सम्यक्। दानिका भगिनी। नेष्यति नेष्यति नेष्यन्ति नेष्यामि नेष्यामः आनेष्यति आनेष्यति आनेष्यन्ति आनेष्यामि आनेष्यामः गास्यति कास्यति कास्यन्ति कास्यामि कास्यामः। सम्यक्। पुनः भगिनी। वदिष्यति मुरारिरूप। वदिष्यन्ति वदिष्यामि वदिष्यामः पठिष्यति पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः। सम्यक्। वाक्यं वदामः। वदिष्यति बालकः वदिष्यति बालकाः वदिष्यन्ति अहं वदिष्यामि वयं वदिष्यामः। पठिष्यति बालकः पठिष्यति पठिष्यति बालकाः पठिष्यन्ति अहं पठिष्यामि वयं पठिष्यामः। लेखिष्यति बालकः बालक लेखिष्यति लिखिष्यति बालकाः बालकाः लिखिष्यन्ति अहं लिखामि वयं लिखामः लेखिष्यामि वयं लेखिष्यामः। मेलिष्यति बालकः मेलिष्यति बालकाः मेलिष्यति बालकाः मेलिष्यन्ति बालकाः मेलिष्यामि वयं मेलिष्यामः। मेलिष्यामः। उत्तमम्। अरविन्द महोदय। क्रियापदकोष्टकमस्ति वा? एकं क्रियापदं स्वीकरोतु वाक्यचतुष्टयम्। अहं बालकः चलति बालकः चलयिष्यति बालकाः चलयिष्यन्ति अहं चलयामि चालयिष्यति वा चलिष्यति वा? भिन्नमस्ति। चलति चालयति चलति चलिष्यति चालयति चालयिष्यति। बालकः चालयिष्यति बालकाः चालयिष्यन्ति अहं चालयामि अहं चालयिष्यामि चालयिष्यामि वयं चालयामः चालयिष्यामः। चिन्ता नास्ति। वदतु। गमिष्यति बालकः गमिष्यति बालकः गमिष्यति बालकाः गमिष्यन्ति अहं गमिष्यामि वयं गमिष्यामः। सम्यक्। अनन्तरं महोदय। आगमिष्यति बालक आगमिष्यति बालकाः आगमिष्यन्ति अहं गमिष्यामि वयं गमिष्यामः। गमिष्यति आगमिष्यति भिन्नमस्ति। चिन्ता नास्ति। अस्तु। श्रीरञ्जनी भगिनी क्रियापदं स्वीकरोतु वाक्यचतुष्टयम्। बालकः गास्यति बालकाः गास्यन्ति अहं गास्यामि वयं गास्यामः। बालकः पास्यति
बालकः पास्यति बालकः पास्यन्ति अहं पास्यामि वयं पास्यामः सम्यक् प्रतिदिनं किं कुर्मः क्रियापदं स्वीकुर्मः प्रतिदिनम् उक्त्वा उक्त्वा अभ्यासं कुर्मः पठति पठिष्यति लिखति लेखिष्यति वदति वदिष्यति सम्यक् दानिका भगिनी बालकाः खादिष्यति बालकाः खादिष्यन्ति अहं खादिष्यामि वयं खादिष्यामः सम्यक् बालकः आगमिष्यति बालकाः आगमिष्यन्ति अहम् आगमिष्यामि वयम् आगमिष्यामः उत्तमं जयकुमार महोदय बालकः पिबष्यति पास्यति बालकः पास्यति बालिका पास्यन्ति अहं पास्यामि वयं पास्यामः बालकः गमिष्यति बालकः गमिष्यति बालकाः गमिष्यन्ति अहं गमिष्यामि वयं गमिष्यामः उत्तमं पूर्णं भगिनि मुरारी गोपाल दास महोदय मौलिका प्रयत्नं करोति वा पठिष्यति मौलिका मुरारी गोपाल दास महोदय वदति अहं पठिष्यति वयं पठिष्यति अहं पठिष्यामि वयं पठिष्यामः उत्तमं बालकः पठिष्यति बालकाः पठिष्यन्ति वदतु बालकः पठिष्यति बालकः पठिष्यामि पठिष्यति पठिष्यन्ति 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 पठिष्यामि पठिष्यामः पठिष्यामि पठिष्यामः वाक्यं बालकः पठिष्यति बालकः पठिष्यति बालकः पठिष्यन्ति अहं पठिष्यामि वयं पठिष्यामः उत्तमं सम्यक् मुरारी गोपाल दास महोदय बालकः पीबयन्ति बालिकः पास्यति अहं बालकाः पास्यन्ति अहं पास्यामि वयं पास्यामः उत्तमं सम्यक् भविष्यत्कालः बालकः अद्य पठति बालकः श्वः पठिष्यति बालकः अद्य खादति बालकः श्वः खादिष्यति सम्यक् बालकः अद्य खादति बालकः ह्यः खादितवान् बालकः अद्य खादति बालकः ह्यः खादितवान् बालकः अद्य धावति बालकः ह्यः धावितवान् धावति धावितवान् खादति खादितवान् बालकः अद्य पठति बालकः ह्यः पठितवान् पठति पठितवान् खादति खादितवान् अत्र पश्यतु वदति वदति उक्तवान् पठति पठति पठितवान् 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 लिखति लिखति लिखितवान् लिखितवान् पाठयति पाठितवान् आगच्छति आगतवान् नमति मिलति मिलितवान् पृच्छति कथयति पिबति
पिबति पिबति पीतवान् पीतवान् खादति खादति खादितवान् खादितवान् गच्छति गच्छति गतवान् गतवान् क्रीडति क्रीडति क्रीडितवान् क्रीडितवान् बालकः अद्य वदति बालकः ह्यः उक्तवान् बालकः अद्य पठति बालकः ह्यः पठितवान् बालकः पठितवान् बालकाः पठितवन्तः बालकः पठितवान् बालकाः पठितवन्तः वान् वन्तः भवान् भवन्तः पठितवान् पठितवन्तः बालकः उक्तवान् बालकाः उक्तवन्तः उक्तवान् उक्तवन्तः पठितवान् पठितवन्तः लिखितवान् पाठितवान् वन्तः आगतवान् आगतवान्तः वन्तः नतवान् नतवन्तः मिलितवान् मिलितवन्तः पृष्टवान् पृष्टवन्तः कथितवान् कथितवन्तः पीतवान् पीतवन्तः खादितवान् खादितवन्तः सम्यक् वाक्यं वदामः गतवान् बालकः गतवान् बालकाः गतवन्तः क्रीडितवान् बालकः क्रीडितवान् तीर्णवान् बालकाः तीर्णवन्तः धावितवान् धावितवन्तः चलितवान् सम्यक् उक्तवान् बालकः उक्तवान् बालकाः उक्तवन्तः पठितवान् पठितवान् बालकाः पठितवन्तः उत्तमम् बालकः पठितवान् बालिका पठितवती बालकः उक्तवान् बालिका उक्तवती बालकः लिखितवान् बालिका उक्तवान् उक्तवती पठितवान् लिखितवान् लिखितवती पठितवान् पाठितवती आगतवान् आगतवती मिलितवान् मिलितवती पृष्टवान् पृष्टवती कथितवान् कथितवती वाक्यं बालकः उक्तवान् बालिका उक्तवती बालकः उक्तवान् बालिका उक्तवती बालकः पठितवान् बालिका पठितवती बालकः लिखितवान् बालिका लिखितवती बालकः पठितवान् पाठितवान् बालिका पठितवती बालकः आगतवती बालकः नतवान् बालिकाः नतवती बालकः नतवान् बालिका नतवती सम्यक् बालिका उक्तवती बालिका पठितवती बालिका लिखितवती बालिका उक्तवती बालिकाः उक्तवत्यः बालिका उक्तवती बालिकाः उक्तवत्यः बालिका पठितवती बालिकाः पठितवत्यः
बालिका बाल- लिखितवती, लिखितवती, बालिकाः लिखितवत्यः यः सम्यक्, उक्तवती उक्तवत्यः, उक्तवत्यः पठितवती पठितवती पठितवत्यः वत्यः लिखितवती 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 लिखितवत्यः लिखितवत्यः पाठितवती पाठितवती पाठितवत्यः आगतवती आगतवती आगतवत्यः आगतवत्यः नतवती नतवती नतवत्यः मिलितवती मिलितवती मिलितवत्यः पृष्टवती पृष्ठवती पृष्ठवत्यः कथितवती कथितवती कथितवत्यः सम्यक् उक्तवान् उक्तवान् उक्तवन्तः उक्तवती उक्तवत्यः पदचतुष्टयम् उक्तवान् उक्तवन्तः उक्तवती उक्तवत्यः पठितवान् पठितवान् पठितवत्यः सम्यक् लिखितवान् लिखितवान् लिखितवत्यः सम्यक् अरविन्द महोदय पाठितवान् पाठितवान्तः पाठितवन्तः पाठितवती पाठितवत्यः अग्रे आगतवान् आगतवन्तः आगतवती आगतवत्यः सम्यक् जयकुमार महोदय नतवान् नतवान् नतवन्तः नतवती नतवत्यः मिलितवान् मिलितवान् मिलितवानः मिलितवन्तः मिलितवान् मिलितवन्तः मिलितवती मिलितवत्यः वत्यः सम्यक् श्रीरञ्जनी भगिनी पृष्टवान् पृष्टवान् पृष्टवत्यः वान् वन्तः पृष्टवन्तः पृष्टवती पृष्टवन्तः वत्यः वत्यः पुनः पृष्टवान् पृष्टवन्तः पृष्टवन्तः पृष्टवती पृष्टवन्त्यः वत्यः वत्यः पुनः कथित कथितवान् कथितवन्तः कथित कथितवान् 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 कथितवन्तः कथितवती कथितवत्यति कथितवत्यः सम्यक् पीतवान् पीतवान् पीतवत्यः पीतवती पीतवत्यन्तः पीतवान् पीतवन्तः पीतवान् पीतवन्तः पीतवती पीतवत्यः सम्यक् उत्तमं किञ्चित् इतोपि अभ्यासं करोतु सम्यक् भवति तानिका भगिनी खादितवान् खादितवान् खादितवन्तः खादितवती खादितवत्यः गतवान् गतवान् गतवन्तः गतवती गतवत्यः क्रीडितवान् क्रीडितवान् क्रीडितवन्तः क्रीडितवती क्रीडितवत्यः सम्यक् वैशाली भगिनी तीर्णवान् क्रीडवान् तीर्णवान् तीर्णवान् तीर्णवती तीर्णवान् तीर्णवन्तः तीर्णवान् तीर्णवन्तः तीर्णवती तीर्णवती तीर्णवत्यः तीर्णवत्यः बालकः अद्य तरति बालकः श्वः तरिष्यति बालकः अद्य तरति बालकः ह्यः तीर्णवान् बालकः ह्यः तीर्णवान् तीर्णवान् तीर्णवन्तः बालकः तीर्णवान् बालकाः तीर्णवन्तः बालिका तीर्णवती
बालिकाः तीर्णवत्यः सम्यक् धावितवान् वदतु धावितवान् धावितवन्ति धावितवन्तः धावितवन्तः धावितवती धावितवत्याः वत्यः सम्यक् वत्यः चलितवान् चलितवान् चलितवन्ति वन्तः वन्तः चलितवन्तः चलितवती चलितवत्या वत्यः वत्यः वान् वन्तः वती वत्यः वदामः वान् वन्तः वती वत्यः वान् वान् वन्तः वती वत्यः वान् उत्तमम् पूनम भगिनी उक्तवती वा वदतु पूनम भगिनी नतवान् नतवान् नतवन्तः नतवती नतवत्यः आगतवान् आगतवान् आगतवन्तः आगतवती आगतिवत्यः आगतवत्यः सम्यक् सर्वे उक्तवन्तः वा आगतवत्यः सम्यक् वाक्यं वदामः उक्तवान् बालकः उक्तवान् बालकाः उक्तवन्तः बालिका उक्तवती बालिकाः उक्तवत्यः पठितवान् बालकः पठितवान् बालकाः पठितवन्तः बालिकाः पठितवती बालिकाः पठितवन्ति उत्तमं पठितवत्यः सम्यक् लिखितवान् बालकः बालकः लिखितवान् सम्यक् पाठितवान् बालकः बालिका पठितवती पाठितवत्यः उत्तमम् अनंत महोदय आगतवान् बालक आगतवान् बालकाः आगतवन्तः बालिका आगतवती बालिकाः वन्त्याः वत्यः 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 आगतवान् आगतवन्तः आगतवती आगतवत्यः नतवान् बालका नतवान् बालकाः नतवन्तः बालिका नतवन्ति बालिका नतवती बालिका नतवती बालिकाः नतवत्यः नतवत्यः सम्यक् दानिका भगिनी मिलितवान् बालकः मिलितवान् बालकाः मिलितवन्तः बालिका मिलितवती बालिकाः मिलितवत्यः पृष्टवान् बालकः पृष्टवान् बालकाः पृष्टवन्तः बालिका पृष्टवती बालिकाः पृष्टवत्यः उत्तमं सम्यक् अरविन्द महोदय भवान् भवती उपयुज्य वदति वा भवान् कथितवान् भवन्तः कथितवन्तः भवान् कथितवान् भवन्तः कथितवन्तः भवती कथितवती भवत्याः कथितवत्यः भवत्यः कथितवत्यः भवत्याः कथितवत्यः अग्रे भवान् पीतवान् भवन्तः पीतवन्तः भवती पीतवती भवत्यः पीतवत्यः पीतवान् पीतवती भवान् वदतु भवान् खादितवान् भवन्तः खादितवन्तः भवती खादितवती भवत्यः खादितवत्यः
जयकुमार महोदय गतवान् गतवती भवान् भवान् गतवान् गतवान् भवत्यः भवती गतवन्तः भवती गतवती भवत्यः गतवत्यः अग्रे भवान् क्रीडितवान् क्रीडितवान् भवान् क्रीडितवान् भवान् भवत्यः क्रीडितवन्तः कृतवन्तः भवती भवती क्रीडितवती कृतवन्ती भवत्यः क्रीडितवत्यः सम्यक् उत्तमं श्रीरङ्गति भगिनी भवान् तीर्णवान् भवतः भवन्तः तीर्णवन्तः भवती तीर्णवती भवत्यः तीर्णवत्यः सम्यक् भवान् धावितवान् भवतः भवन्तः धावितवन्तः भवती धावितवती भवत्याः भवत्यः धावितवत्यः उत्तमम् अन्य कः अस्ति सर्वे उक्तवन्तः वा पूर्णं वैशाली भगिनी वद भवान् धावितवान् धावितवान् भवन्तः धावितवन्तः भवती धावितवती भवत्यः धावितवत्यः भवान् चलितवान् भवन्तः चलितवन्तः भवती चलितवती भवन्त्यः चलितवत्यः सम्यक् उत्तमम् एवम् अभ्यासं कुर्मः पठति पठति पठन्ति पठामि पठामः पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः पठतु पठन्तु पठितवान् पठितवन्तः पठितवती पठितवत्यः बालकः पठति बालकाः पठन्ति अहं पठामि वयं पठामः बालकः पठिष्यति बालकाः पठिष्यन्ति अहं पठिष्यामि वयं पठिष्यामः भवान् पठतु भवन्तः पठन्तु भवती पठतु भवत्यः पठन्तु बालकः पठितवान् बालकाः पठितवन्तः बालिका पठितवती बालिकाः पठितवत्यः एवं 16 वाक्यानि अभ्यासं कुर्मः अग्रिमशनिवासरे पुनः पठामः अस्तु एकमेकं वाक्यं वदति वा न दृष्ट्वा क्रियापदकोष्टकमस्ति एकं क्रियापदं स्वीकरोतु वाक्यचतुष्टयं वदतु वदतु अरविन्द महोदय बालकः पठति बालकाः पठन्ति बालकः पठिष्यति अहं पठामि वयं पठामः बालकः पठिष्यति बालकाः पठिष्यन्ति अहं पठिष्यामि वयं पठिष्यामः बालकः भवान् पठिष्यति भवान् पठतु भवान् पठतु भवन्तः पठन्तु भवती पठतु भवत्यः पठन्ति बालकः उक्तवान् बालकः पठितवान् बालकः पठितवान् बालकाः पठितवन्तः बालिका पठितवती बालिकाः पठितवत्यः सम्यक् एवम् अभ्यासं कुर्मः अस्तु अग्रे अपि इति पठितवन्तः
बालकः पठति बालिका पठति बालकः पठति बालिका अपि पठति दानिका भगिनी संस्कृतं पठति श्रीरञ्जनी भगिनी संस्कृतं पठति दानिका भगिनी संस्कृतं पठति श्रीरञ्जनी भगिनी अपि संस्कृतं पठति अपि जनकः गच्छति जननी कार्यालयं गच्छति जनकः कार्यालयं गच्छति जननी अपि कार्यालयं गच्छति अपि पठितवन्तः एकवारम् उक्त्वा अग्रे गच्छामः वाक्यं वदामः वा पुत्रः क्रीडति पुत्री क्रीडति पुत्रः क्रीडति पुत्री अपि क्रीडति सहोदरः खादति सहोदरी खादति सहोदरः खादति सहोदरी अपि खादति जनकः गच्छति जननी गच्छति जनकः गच्छति जननी अपि गच्छति शीघ्रं शीघ्रम् एकं वाक्यम् उक्त्वा अग्रे गच्छामः वदतु श्रीरञ्जनी भगिनी पुत्रः पठति पुत्री पठति पुत्रः पठति पुत्री अपि पठति अनन्तमहोदय जनकः खादति जननी खादति जनकः खादति जनकी जनकी जननी अपि खादति जयकुमार महोदय सहोदरः क्रीडति सहोदरी क्रीडति सहोदरः क्रीडति सहोदरी अपि क्रीडति वैशाली भगिनी जननी गायति पुत्री गायति जननी गायति पुत्री अपि गायति पुनः भगिनी जनकः क्रीडति पुत्रः क्रीडति जनकः क्रीडति पुत्रः क्रीडति जनकः क्रीडति पुत्रः अपि क्रीडति अरविन्द महोदय जननी पचति पुत्री पचति जननी पचति पुत्री अपि पचति दानिका भगिनी पुत्रः क्रीडति पुत्री क्रीडति पुत्रः क्रीडति पुत्री अपि क्रीडति सम्यक् मुरारी गोपालदास महोदय अस्ति वा बालकः पठति बालिका पठति मौलिकः अस्ति वा अस्तु अपि इति स्पष्टमस्ति किल रामः वनं गच्छति सीता वनं गच्छति रामः वनं गच्छति सीता अपि वनं गच्छति दानिका भगिनी संस्कृतं पठति श्रीरञ्जनी भगिनी संस्कृतं पठति दानिका भगिनी संस्कृतं पठति श्रीरञ्जनी भगिनी अपि संस्कृतं पठति दानिका भगिनी संस्कृतं पठति श्रीरञ्जनी भगिनी संस्कृतं पठति पूनम भगिनी संस्कृतं पठति वैशाली भगिनी संस्कृतं पठति दानिका भगिनी श्रीरञ्जनी भगिनी पूनम भगिनी वैशाली भगिनी च संस्कृतं पठन्ति च अरविन्द महोदय पठति अनंत महोदय पठति अरविन्द महोदय पठति अनंत महोदय अपि पठति अरविन्द महोदय पठति अनंत महोदय पठति जयकुमार महोदय पठति मुरारी गोपालदास महोदय पठति अरविन्द महोदय अनंत महोदय जयकुमार महोदय मुरारी गोपालदास महोदय च पठन्ति कृष्णः विद्यालयं गच्छति गोविन्दः विद्यालयं गच्छति रामः विद्यालयं गच्छति कृष्णः गोविन्दः रामः च विद्यालयं गच्छन्ति च स्यूते पुस्तकमस्ति लेखनी अस्ति स्यूते पुस्तकमस्ति लेखनी अपि अस्ति स्यूते पुस्तकमस्ति लेखनी अस्ति दूरवाणी अस्ति स्यूते पुस्तकं लेखनी दूरवाणी च सन्ति माताजी वो सह आपने जो बताया था व्हाट इज सह देन जनकः पुत्रः जनकेन सह गच्छति तत्र अर्थः भिन्नः अस्ति सीता रामेण सह गच्छति सीता गच्छति रामः अपि गच्छति ओके ठीक थैंक यू च स्यूते पुस्तकमस्ति लेखनी अस्ति दूरवाणी अस्ति स्यूते पुस्तकं लेखनी दूरवाणी सन्ति सम्यक् पुत्रः क्रीडति पुत्री क्रीडति सहोदरः क्रीडति सहोदरी क्रीडति पुत्रः पुत्री सहोदरी च क्रीडन्ति पुत्रः पुत्री सहोदरः सहोदरी च क्रीडन्ति
बालकः पठति बालिका पठति पुत्रः पठति पुत्री पठति बालकः बालकः बालिका बालिका पुत्रः पुत्रः पुत्री पुत्री च पठन्ति पठन्ति जनकः गच्छति जननी गच्छति पुत्रः गच्छति पुत्री गच्छति जनकः जननी पुत्रः पुत्री च गच्छन्ति गच्छन्ति जननी रोटिकां पचति जननी अन्नं पचति जननी रोटिकां पचति जननी अन्नम् अपि पचति जननी रोटिकां पचति जननी अन्नं पचति जननी शाकं पचति जननी रोटिकां अन्नं शाकं पचति सम्यक् बालकः संस्कृतं पठति गणितं पठति आङ्ग्लं पठति बालकः संस्कृतं गणितं आङ्ग्लं च पठन्ति पठति बालकः पठति बालकः संस्कृतं गणितम् आङ्ग्लं च पठति बालकः क्रीडति बालकः क्रिकेट् क्रीडति बालकः फुट्बाल् क्रीडति बालकः टेनिस् क्रीडति बालकः क्रिकेट फुटबॉल टेनिस च क्रीडति बालकः टेनिस् फुट्बाल् क्रिकेट् च क्रीडति क्रीडन्ति न बालकः क्रीडति एकः बालकः क्रीडति जनकः आपणं गच्छति जनकः मन्दिरं गच्छति जनकः कार्यालयं गच्छति जनकः आपणं मन्दिरं कार्यालयं गच्छति सम्यक् उत्तमम् सरलमस्ति वदामः अनन्तरं वद जननी मंदिर गच्छति बालिका मंदिर गच्छति जनकः मन्दिरं गच्छति जनकः मंदिर गच्छति जननी बालिका जनकः अपि गच्छति मंदिरं गच्छति च मंदिरं गच्छति गच्छति गच्छन्ति चिन्ता नास्ति वदतु बालक आपणं गच्छति बालिका आपणं गच्छति सहोदरी आपणं गच्छति बालक बालिका सहोदरी च आपणं गच्छति उत्तमं श्रीरङ्गति जनकः बालकः क्रीडति बालकः क्रिकेट् क्रीडति बालकः टेन्निस् क्रीडति बालकः फुट्बाल् क्रीडति बालकः टेन्निस् क्रिकेट् फुट्बाल् च क्रीडति सहोदरः खादति सहोदरी खादति पुत्री खादति पुत्र खादति सहोदर सहोदरी पुत्री पुत्र स खादति च खादति अरविन्द महोदय स्यूते किं किम् अस्ति वदतु च उपयुज्य स्यूते लेखनी धनं दूरवाणी च सन्ति उत्तमं सम्यक् दानिका भगिनी कपाटिकायां किं किम् अस्ति वदतु कपाटिकायां धनम् अस्ति कपाटिकायां वस्त्रम् अस्ति कपाटिकायां पाञ्चालिका अस्ति कपाटिकायां धनं वस्त्रं पञ्चलिका च सन्ति उत्तमं सम्यक् जयकुमार महोदय च जनकः कार्यालय गच्छति जनकः मन्दिरं गच्छति जनकः आपणं गच्छति जनकः कार्यालयं मन्दिरम् आपणं च गच्छति
उत्तमं वैशाली भगिनी सम्यक् जनकः विद्यालयं गच्छति। जननी विद्यालयं गच्छति। बालकः विद्यालय गच्छति। बालिका विद्यालयं गच्छति। जनकः जननी बालकः बालिका च विद्यालयं गच्छन्ति। उत्तमं सम्यक् पूनं भगिनी अस्तु च अनन्तरं भूतकालः बालकः पठितवान् बालकाः पठितवन्तः बालिका पठितवती बालिकाः पठितवत्यः भवान् पठितवान् भवन्तः पठितवन्तः भवती पठितवती भवत्यः पठितवत्यः मम एकः प्रश्नः अस्ति अहं किं भवति किं भवति how are you अहं बालकः पठितवान् अहं पठितवान् अहं पठितवामि अनन्तमहोदयः अस्ति अनन्तमहोदयः वदति अहं पठितवान् श्रीरञ्जनी भगिनी अस्ति अहं पठितवती दानिका भगिनी अस्ति अहं पठितवती जयकुमार महोदयः अस्ति अहं पठितवान् पठितवती अहं पठितवान् अहं पठितवती अहं खादितवान् अहं खादितवती किम् उक्तवती सम्यक् स्मरन्ति किल अस्तु शान्तिमन्त्रम् उक्त्वा समापयामः अनन्तरं भाषणम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः हरे कृष्ण हरे कृष्ण माता। हरे कृष्ण